नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलवेदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय, ॐ नमो विघ्नराजाय, ॐ नमो गणपतये नमः। त्वं चित्तं, त्वं बुद्धिं, त्वं मनं, त्वं अहङ्कारः, त्वं ज्ञानं, त्वं धृतिं, त्वं स्मृतिं, त्वं ब्रह्मा, त्वं विष्णुः, त्वं रुद्रः, त्वं इन्द्रः, त्वं अग्निः, त्वं वायु, त्वं सूर्यः, त्वं चन्द्रमा, त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम्। एतत्त्वं मन्त्रः गकारः पूर्वरूपम्, अकारो मध्यरूपमा, अनुस्वारश्चान्त्यरूपं, बिन्दुरुक्तरूपं, नादः सन्धानं, सङ्गंहितं, स षडजः, स मे घनः, एष गणेशविद्या गणकर्षिः। निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलवेदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय, ॐ नमो विघ्नराजाय, ॐ नमो गणपतये नमः। त्वं चित्तं, त्वं बुद्धिं, त्वं मनं, त्वं अहङ्कारः, त्वं ज्ञानं, त्वं धृतिं, त्वं स्मृतिं, त्वं ब्रह्मा, त्वं विष्णुः, त्वं रुद्रः, त्वं इन्द्रः, त्वं अग्निः, त्वं वायु, त्वं सूर्यः, त्वं चन्द्रमा, त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम्। एतत्त्वं मन्त्रः गकारः पूर्वरूपम्, अकारो मध्यरूपमा, अनुस्वारश्चान्त्यरूपं, बिन्दुरुक्तरूपं, नादः सन्धानं, सङ्गंहितं, स षडजः, स मे घनः, एष गणेशविद्या गणकर्षिः। निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलवेदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय,
चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं सङ्गंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं सङ्गंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं
पूर्वमुच्चार्थ वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्थ वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्थ वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः
स मे घनः एष गणेशविद्यागणकर्षिः निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्यागणकर्षिः निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्यागणकर्षिः निच्रुद्रः गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि
त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय, ॐ नमो विघ्नराजाय, ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम्। एतत्त्वं मन्त्रः गकारः पूर्वरूपम्, अकारो मध्यरूपमा, अनुस्वारश्चान्त्यरूपं, बिन्दुरुक्तरूपं, नादः सन्धानं, सङ्गंहितं, स षडजः, स मे घनः, एष गणेशविद्या गणकर्षिः, निच्रुद्रः, गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलवेदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय, ॐ नमो विघ्नराजाय, ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम्। एतत्त्वं मन्त्रः गकारः पूर्वरूपम्, अकारो मध्यरूपमा, अनुस्वारश्चान्त्यरूपं, बिन्दुरुक्तरूपं, नादः सन्धानं, सङ्गंहितं, स षडजः, स मे घनः, एष गणेशविद्या गणकर्षिः, निच्रुद्रः गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलवेदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय, ॐ नमो एकदन्ताय, ॐ नमो गजमुखाय, ॐ नमो विघ्नराजाय, ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं
स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायु त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः। गोविन्दं पूर्वमुच्चार्य वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं
तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः गोविन्दं पूर्वमुच्चार्त वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलवेदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमा। ॐ नमो वक्रतुण्डाय ॐ नमो एकदन्ताय ॐ नमो गजमुखाय ॐ नमो विघ्नराजाय ॐ नमो गणपतये नमः। त्वं चित्तं त्वं बुद्धिं त्वं मनं त्वं अहङ्कारः त्वं ज्ञानं त्वं धृतिं त्वं स्मृतिं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वः गोविन्दं पूर्वमुच्चार्त वर्णादिं तदन्ततरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण त्रद्धम् एतत्त्वं मन्त्रः गकारः पूर्वरूपम् अकारो मध्यरूपमा अनुस्वारश्चान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्धानं संगंहितं स षडजः स मे घनः एष गणेशविद्या गणकर्षिः निच्रुद्रः
गायत्री छन्दः गणपतिर्देवता। ॐ